ओम श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्रीमात्रे नमः। श्री रुद्रमु सप्तमानुवाकमु। नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे प्रमुषाय च नमो दूताय च प्रहिताय च नमो निशिंगिने चेषुदमते च नमो तीक्ष्णे शवे चायुधने च नमो स्वायुधाय च सुदन्वने च नमः सुत्याय च पत्याय च नमः काठ्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वटत्याय च नमः वर्षाय च नमः मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमः वास्तव्याय च वास्तुपाय च। ओम नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषंगिने चेषुदमिते च नमो तीक्ष्णे शवे चायुधने च नमो स्वायुधाय च सुदन्वने च सुत्याय च पत्याय च नमः काठ्याय च नीप्याय च नमः सूध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमो ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च। ओम नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषंगिने चेषुदमते च नमो तीक्ष्णे शवे चायुधने च नमः स्वायुधाय च सुदन्वने च नमः सुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च नमो वेग्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च। ओम नमो ओम नमः शिवाय। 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 सर्वमंगल।